नमोऽस्तु तुभ्यं प्रणदार्तिहन्त्रे कर्त्रे समस्तस्य मनोरथानां धात्रे रथानां परतारकस्य हन्त्रे प्रचण्डासुरतारकस्य अमूर्तमूर्ताय सहस्रमूर्तये गुणाय गुण्याय परात्पराय अपारपराय परात्पराय नमोऽस्तु तुभ्यं शिखिवाहनाय। नमोऽस्तु ते ब्रह्मविदाम्बराय दिगम्बरायाम्बरसंस्थिताय हिरण्यवर्णाय हिरण्यबाहवे नमो हिरण्याय हिरण्यरेतसे। तपसस्वरूपाय तपोधनाय तपःफलानां प्रतिपादकाय सदा कुमाराय हिमारकारिणे धृणीकृतैश्वर्यविरागिणे नमः। नमोऽस्तु तुभ्यं चरजन्मने विभो।